श्रीशैलेशतया पात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिम् यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहदस्त्रिधराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रीमते रामानुजाय नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। श्रियः कान्तोऽनन्तो वरगुणगणैकास्पदवपुः हताशेषावद्यः परमखपदो वाङ्मनसयोः अभूमिर्भूमिर्यो न तजनदृशाम् आदिपुरुषो मनस्तत्पादाब्जे परिचरणसक्तं भवतु मे। प्रणम्य शिरसाचार्यंस्तदादिष्टेन वर्त्मना ब्रह्मसूत्र पदान्तस्थवेदान्तः प्रकाश्यते। श्रीमद्वेदान्तदीपे तृतीये साधनाध्याये द्वितीयः उभयलिङ्गपादः। अत्र वैराग्यपाद आनन्तरिकः अयम् उभयलिङ्गपादः। परमपुरुषस्य सर्वकारणस्य भगवतो नारायणस्य सविशेषाद्वैतस्वरूपस्य तस्य उभयलिङ्गत्वम् उभयविशेषणवैशिष्ट्यं विशेषतः हेयप्रत्यनीकत्वं समस्तकल्याणगुणाकरत्वरूपं लिङ्गद्वयं हेतुद्वयं तदीयम् अनितरसाधारणं श्रुत्युक्तम् उपपाद्य दर्शयितुम् अयं पादः। तदत्र समस्त प्रपञ्चस्यास्य कारणत्वं परमपुरुषे अंगीकृत्य उपपाद्यते। तर्हि स्वप्नेपि जीवेन अनुभूयमानानां पदार्थानामपि सर्जनं सृष्टिं सः परमपुरुषः एव करोति इति तत्पदार्थानामपि स्वाप्निकानामपि पदार्थानां स्रष्टृत्वं परमपुरुषे एव इति च संसाध्य उपपाद्यते। प्रायः स्वप्नः भ्रमरूपः इत्येवं रूपेण बहूनां दार्शनिकानां लोकेपि विद्यमानानां च सर्वेषाम् अभिप्रैतिः। सत्यं भ्रम इति व्यवहारस्य तत्र विद्यमानत्वात् सः भ्रमरूपः एव इति तु व्यवह्रियते। नैयायिकादयोऽपि युक्तियुक्त आलोचनचतुराः अस्य भ्रमरूपत्वमेव उपपाद्य अध्यात्मलोकमेव एकरीत्या भ्रामयन्ति। अतः तत्तादृशानां कृतेपि प्रत्युत्तररूपेण भगवान् व्यासः
सृष्टिकर्तृत्वं परमपुरुषे अङ्गीकृतं चेत् स्वाप्निकानामपि पदार्थानां स्रष्टा स एव खलु भवेत्। लोके तु जीवविशेषरूपेण विद्यमानाः कुलालकुविन्दादयः घटपटादीनां सर्जनादिकं कुर्वन्ति चेदपि तत्तदन्तर्यामिरूपेण स एव पूर्णपुरुषोत्तमः तत्सर्वमपि सृजति इति तत्कारणत्वमेव अन्ततो गत्वा मुख्यं कारणत्वं तस्मिन्नेव प्रतिपाद्यते। तर्हि स्वाप्निकानामपि पदार्थानां स एव खलु स्रष्टा भवेत्, अन्यः कः स्यात्। लोकेपि अस्मत्कर्मानुगुणमेव अस्मत्कृते बहूनां पदार्थानां सृष्टिकारणत्वेन रूपेण नियोजयति। तदानीमपि स्रष्टृत्वं तस्मिन्नेव। तर्हि स्वाप्निकपदार्थानामपि स्रष्टृत्वं तस्मिन्नेव स्यात्। यथा लोके पदार्थाः अनुभूयन्ते तथा स्वप्नेपि तेषां पदार्थानां रथतुरगादीनाम् अनेक सुखानांच अनुभवः भवति, दुःखानांच भवति। स च अनुभवः अपलपितुं शक्यः नास्ति। यतोहि पूर्णरूपेण तदानन्दं सः स्वप्ने अनुभवति। पूर्णरूपेण स्वप्ने सस्वेदो भूत्वा दुःखादिकमपि अनुभुङ्क्ते। भीतभीतश्च भूत्वा स्वप्ने एषः दुःखादिमुखमपि अनुभवति। अतः अनुभवः अपलपितुं शक्यः एव नास्ति। यथा पुरतो विद्यमानस्य घटपटादीनाम् अनुभवो भवति, प्रत्यक्षता च भवति, तथैव स्वप्नेपि साक्षात् दर्शनमेव करोति, वार्तालापादिरूपव्यवहारादिकं करोति, अन्नपानादि भोगरूप अनुभवं प्राप्नोति, इतोपि विशिष्टवेषेण च गमनागमनाद्यनुभवादिकमपि अवाप्नोति। अतः स च अनुभवः सत्यः एव। अतः स्वप्नः अपि सत्यः एव। स च स्वप्नः मिथ्या न भवितुमर्हति, परन्तु मिथ्या इति व्यवहारः अस्ति, भ्रमः इति व्यवहारः वर्तते। स च व्यवहारः स्वप्न अनन्तरम् अनुभूतस्य वस्तुनः अनुपलब्ध्या क्रियमाणः व्यवहारः। अतः स च अनुभव व्यवहारोऽपि वर्तते। स च व्यवहारः वस्तुनः अनुपलब्ध्या क्रियमाणः। अतः तत्पूर्वम् अनुपलब्धेः पूर्वं पदार्थानुपलब्धेः पूर्वं स्वप्ने योऽयं स्वाप्निकः अनुभवः समुपजातः सः अनुभूतत्वात् साक्षात्कृतत्वात् पूर्णरूपेण सुखाद्य अनुभूतेः अपलपितुम् अशक्यत्वात् भ्रमरूपः भवितुमेव नार्हति। स्वप्नशास्त्रादिकमपि आमूलचूलम् आलोकयामः चेत् तदवगन्तुं प्रभवामः। अध्यात्मलोकेन सह च अस्य सम्बन्धादिकं कृत्वैव अस्माभिः एतत् विचिन्तनीयं विचारणीयम्।
जाग्रद्लोके यत् अनुभोक्तुं न शक्यते तत्तादृशमपि कदाचित् परमपुरुषः जीवस्य कृते तदीयकर्मानुगुणम् अनुभवादिकं स्वप्ने प्रयच्छति। यद् जाग्रदवस्थायाम् अनुभवति तत्तादृशमपि चित्रविचित्ररूपेण अस्मदीयकर्मानुगुणम् अस्मत्कृते परमपुरुषः अनुभावयति। तत्तदनुभवानुगुणत्वेन रूपेण स च परमपुरुषः स्वाप्निकान् पदार्थान् स्वयं सृजति इति स्पष्टरूपेण श्रुतौ अपि उपपादितत्वात् अयं स्वाप्निकः अनुभवः भ्रमरूपः भवितुमेव नार्हते, मिथ्यारूपस्तु सर्वथा न। श्रुत्युक्तक्रमेण स्वाप्निकपदार्थानां सर्जनं परमपुरुषः करोति इति संसाध्य अस्मिन् अधिकरणे निरूपयति। तदिदं कथमिति आलोकयामः। तदादौ अस्य अधिकरणस्य पारायणम्। स्वप्नमधिसन्ध्ये सृष्टिराहहि स्वप्नमधिकृत्य श्रूयते न तत्र रथा रथयोगान् पन्थानो भवन्ति अथ रथान् रथयोगान् पथसृजते इत्यारभ्य अथ तेषां तान् पुष्करिण्यः स्रवन्त्यः सृजते स हि कर्ता इति। किं स्वाप्नानामर्थानां स्रष्टा जीव एव उत परमात्मा इति संशयः। स्वप्नदृशो जीवस्य सन्निधानात् स हि कर्ता इति स एव परामृश्यते। जीवस्यापि सत्यसंकल्पत्वं प्रजापतिवाक्योदितमिति स एव स्रष्टा इति पूर्वः पक्षः। राद्धान्तस्तु जीवस्य सत्यसंकल्पत्वं स्वाभाविकमपि संसारदशायां परमपुरुषसंकल्पात् तिरोहितमिति न जीवस्य सत्यसंकल्पमात्रेण स्रष्टृत्वम् उपपद्यते। अतः परमपुरुष एव सकलेतरपुरुषानुभवविषयान् तत्तत्पुरुषमात्रानुभाव्यान् तत्तत्कालावसानान् स्वप्नार्थान् स्वाप्नार्थान् सृजति। सूत्रार्थस्तु सन्ध्ये स्वप्ने श्रूयमाणा रथादिसृष्टिः स्वप्नदशा जीवेन कृताः कुतः आहहि स हि कर्ता इति प्रकृतस्य तस्यैव परामर्शात् इत्यर्थः। निर्मातारञ्चैके पुत्रादयश्च येनमेव जीवन् निर्मातारं स्वाप्नानामर्थानां एते शाखिनः अधीयते। य एषु सुप्तेषु जागर्ति कामं कामं पुरुषो निर्मिमाणः इति। अत्र कामशब्दनिर्दिष्टः काम्यमानतया पुत्रादय एव च शब्दोवधारणे अत्र हि सर्वान् कामान् इति कामशब्देन प्रस्तुतान् शतायुषः पुत्रपौत्रान् वृणीष्व इति विविनक्ति। मायामात्रं तु कार्त्स्न्येनानभिव्यक्तस्वरूपत्वात् तु शब्दात् पक्षो विपरिवर्तते। न जीवेन सृष्टं स्वाप्नमर्थजातम् अपि तु पारमेश्वरमायामात्रम्। सकलेतरपुरुषानुभवविषयं तदेकानुभाव्यं तत्कालावसानम् आश्चर्यरूपम् अर्थजातम् ईश्वरः सृजति इत्यर्थः। जीवस्य स्वतः सत्यसंकल्पत्वादेः कृत्सस्य संसारदशायाम् अनभिव्यक्तस्वरूपत्वात्
तस्य हि सत्यसङ्कल्पमात्रेण स्रष्टृत्वं नोपपद्यते। कामं कामं पुरुषो निर्मिमाणः इति च परमपुरुषमेव निर्मातारमाः। य एषु सुप्तेषु जागर्ति कामं कामं तस्मिल्लोकाश्रिताः सर्वे तदु नात्येति कश्चन इति उपक्रमोपसंहारयोः परमपुरुष असाधारणधर्मप्रतीतेः स हि कर्ता इति च तेन ऐकार्थ्यात् परमपुरुषमेवाह। स्वाभाविकं चेत् जीवस्य सत्यसङ्कल्पत्वादिकं कथं अभिव्यज्यते इत्याशङ्क्याः। पराभिध्यानात् तु तिरोहितं ततो ह्यस्य बन्धविपर्ययौ। दुशब्दशङ्कानिवृत्त्यर्थः परमपुरुषाभिध्यानात् अस्य स्वाभाविकं रूपम् अनादिकर्मप्रवाहेण कृतापराधतया तिरोहितं ततो हि अस्य बन्धविपर्ययौ। ततः परमपुरुषसङ्कल्पादेव हि अस्य जीवस्य बन्धविपर्ययौ संसारमोक्षौ श्रूयते। को ह्येवान्यात् कः प्राण्यात् यदेष आकाश आनन्दो न स्यात्। एष ह्येवानन्दयाति परं ज्योतिरुपसम्पद्य स्वेन रूपेणाभिनिष्पद्यते इत्यादौ। देहयोगाद्वासोऽपि सोऽपि तिरोधानभावोऽपि देहयोगाद्वा भवति। वा शब्दो विकल्पार्थः व्यवस्थितश्च विकल्पः देवमनुष्यादिदेहाकारपरिणताचिद्योगात् सृष्टिवेलायां नामरूपविभाग अनर्ह सूक्ष्मदशापन्नाचिद्योगेन प्रलयकाले। सूचकश्च हि श्रुतिः आचक्षते च तद्विदः। इतश्च स्वप्नाः रथादयो न जीवसङ्कल्पकृताः यथः स्वप्नः शुभाशुभयोः सूचकः इति श्रुतिरेवाः। यदा कर्मसु काम्येषु स्त्रियं स्वप्नेषु पश्यति समृद्धिं तत्र जानीयात्। तस्मिन् स्वप्ननिदर्शने अथ स्वप्ने पुरुषं कृष्णं कृष्णदन्तम् इत्यादिषु स्वप्नाध्यायविदश्चाचक्षते। जीवसङ्कल्पकृतत्वे हि सूचकत्वं न सम्भवति। सत्यसङ्कल्पकृतत्वे हि शुभानामेव सूचकान् अर्थान् सृष्ट्वा तानेव सृजति। अतः स्वाप्नानाम् अर्थानां परमपुरुष एव स्रष्टा इति सन्ध्याधिकरणम्। अग्रे तदभावाधिकरणम्। स्वप्नमधिकृत्य श्रूयते। श्रुतिः वक्ति किमिति? न तत्र रथयोगाः न तत्र रथयोगाः न पन्थानो भवन्ति। तत्र स्वप्ने रथाः न भवन्ति रथयोगाः पन्थानः न भवन्ति रथयोगाः अपि न भवन्ति। स्वप्नं पश्यति स्वप्ने रथं पश्यति रथम् आरुह्य गच्छन्तं स्वामेव पश्यति अनुभवति। स्वां नीयमानाः अपि अन्ये पदातिगाः पदमनुसृत्य ये गच्छन्ति तत्तादृशाः पदचरणाः। एषः रथे गच्छति पदातिनः पद्भ्यां धावन्तो गच्छन्ति। केचन तु पदातिनः अश्वारूढाः गजारूढाः
एवं उष्ट्राद्यारूढ़ाः सहैव गच्छन्ति। रथम् आरुह्य गच्छतः एतस्य रक्षणार्थं रक्षकभटरूपेण एते गच्छन्ति। तदपि स्वप्ने पश्यति, राजमार्गं पश्यति, स्वागतं कुर्वाणः अनेकाः अनेके तानपि पश्यति। तदर्थं वक्ति तत्र रथोऽपि न भवति, रथयोगः अपि एतस्य कृते न भवति, पन्थानः अपि न भवन्ति। तर्हि सः नास्ति, परन्तु सः सृजते, तस्य सृष्टिं करोति। तत्र स्वप्ने रथानां सृष्टिं, रथयोगानां सृष्टिं, रथयोग रथसम्बन्धविशिष्टपन्थानः मार्गाः तस्यापि सृष्टिं करोति। रथान् रथयोगान् पथः सृजते। तावदेव न तत्र वेशान्तः पुष्करिण्यः स्रवन्त्यः भवन्ति। वेशान्तः वेश्म इति चेत् गृहं, गृहस्य अन्तः एव, यतोहि गृहे स्वपति एषः निद्राति, तत्कृते गृहस्य अन्तः एव पुष्करिण्यः। कीदृश्यः पुष्करिण्यः? स्रवन्त्यः पुष्करिण्यः। पुष्करादि विविध फलादि विशिष्ट सस्यादि संपूर्ण कमलादि पुष्प भरितानांच एतेषां तादृशानां पुष्करिणीनां जलाशयानां स्रवन्त्यः पुष्करिण्यः प्रवाहरूपेण प्रवहमानानां एतादृशानां दर्शनं करोति। वर्षाकालः, अतः पुष्करिण्यः अपि स्रवन्त्यः भवन्ति। पूर्णो भवति चेत् बहिरायाति, तदानीं स्रावः भवति, अन्यस्मात् जलम् आगच्छति, इतः अधिकं जलं बहिर्निर्गच्छति। एवं उत्तमोत्तमरूपेण भव्य सुन्दररूपेण च स्वप्नादिकम् आलोकयति। अतः तत्र भक्ति न भवन्ति एते, एताः पुष्करिण्यः अपि न भवन्ति। तर्हि तान् कूपादीन् ताः पुष्करिण्यः सः सृजते, अतः स हि कर्ता। स एव अस्मत्कृते स्वप्नकाले अनुभवयोग्यत्वेन रूपेण तेषां कूपादीनां पुष्करिण्यादीनां कदाचित् नद्यादीनामपि सर्जनं गृहस्य अन्तः एव करोति। स्वपमानः एषः, निद्रापरायणः एषः स्वप्नकाले एतत् सर्वमपि अनुभवति। सः इति जीवो वा? सः इति शब्दः जीवशब्दवाच्यः वा? परमात्मा स हि कर्ता, सः सृजते। स्रवन्त्यः पुष्करिण्यः सृजते, यः सृजते सः कर्ता। सर्जनं कः करोति? सः। अत्र
इति तथयोगः न पन्थाः इत्येनं खलु तत्र पन्थानः न भवन्ति परन्तु दर्शनं भवति तस्य सृष्टिं सः करोति स हि कर्ता एकत्र स्वप्ने एते पदार्थाः न भवन्ति इत्युक्त्वा अपरत्र पुष्करिण्यादि स्वाप्निकान् पदार्थान् सः सृजति अतः सः कर्ता इति स्पष्टरूपेण उपपादनमपि करोति अतः स्वाप्निकानां तत्तत्पुरुष अनुभाव्यानां च पदार्थानां स्रष्टा तदानीमेव खलु चिदचित् विशिष्टस्य समस्तस्य प्रपञ्चस्य स्रष्टृत्वं परमपुरुषे सिद्धं भवति अन्यथा सृष्टिस्थितिलयरूपकार्यत्रये सृष्टिकार्ये एव तः पूर्णरूपेण कर्ता भवितुमेव नार्हति यदि जीवः सृजति तर्हि अतः स्वाप्निकानपि पदार्थान् स एव सृजति इति श्रुतिराह तत्र सन्देहः स हि कर्ता इत्येव वर्तते तत्र परमात्मा इति वक्तुं कोऽपि परमात्मवाचकः शब्दः नास्ति अतः अत्र स्वप्ने पदार्थानां स्रष्टा कः इति प्रश्नः किं परमात्मा उत जीवः यतोहि मया यथा चिन्तितं तथा मत्कृते स्वाप्निकानां पदार्थानाम् अनुभवः भूयमानः आलोक्यते मदीयं चिन्तनं दिव्यदेशविषयकम् अभवच्चेत् दिनत्रयावधि तदेव चिन्तयन् वर्ते तदेव पठन् वर्ते तदेव शृण्वन्नपि वर्ते अतः तदनुगुणत्वेन रूपेण मत्कृते तत्तादृशाः एव स्वप्ने पदार्थाः दृष्टाः भवन्ति दिव्यदेशादीनामेव दर्शनं भवति अतः तत्र कर्ता अयं जीवः एव खलु भवेत् परमात्मा एव इति किम् यतोहि परमात्मवाचकः शब्दः अपि तत्र नास्ति केवलं सर्वनाम्ना उच्यते स हि कर्ता इति सः योऽपि कोऽपि भवितुमर्हति अतः जीवविशेषे एव कर्तापि भवितुमर्हति इत्याकारक अभिप्रायेण आगतोऽयं विचारः अतः तत्र संशयः किं सृष्टा जीवः उत परमात्मा इति स्वप्नदर्शनं तु जीवस्य कृते एव भवति जीव एव समीपे विद्यमानः स्वप्नानुभवे अतः स्वाप्निकान् पदार्थान् एष एव सृजति इति किमर्थं न स्वीकर्तुं शक्यते यदि भौतिकरूपेण पदार्थः सृज्यमानो भवति तदानीम् अन्येषां बहूनां सहयोगादिद्वारा कर्तव्यं भवति इत्यपि वक्तुं शक्यते तत्तु स्वतः मम न भवति अतः मदन्तर्यामी सह करोति इत्यपि वक्तुं शक्यते अत्र तु स्वाप्निकः पदार्थः भ्रमरूपः पदार्थः तस्य स्रष्टा तु एषः परमपुरुषः एव इति किमर्थम् अतः सः जीवः एव स्वस्वविषयकस्वाप्निकान् पदार्थान् सृजति इति किमर्थं नाङ्गीकर्तुं शक्यते अतः अयं संशयः समुत्पन्नः तत्र
सही कर्ता इत्येव उच्यते परामर्शः अस्ति वाक्ये। सः चेत् पूर्वोक्तः कः पूर्वोक्तः कः सत्यसङ्कल्पत्वात् विशिष्टः। सत्यसङ्कल्पवैशिष्ट्यं तु जीवे अपि अस्ति। जीवोऽपि सत्यान् सङ्कल्पान् करोति, तदनुगुणमेव सर्जनं करोति। मया एतादृशः सङ्कुलविशेषः गृहविशेषः निर्मेयः इति सङ्कल्पः क्रियते, तदनुगुणत्वेन रूपेण अहं सर्जनं करोमि। अतः सृष्टत्वं जीवसामान्येऽपि भवितुमर्हति। मदीयस्वाप्निकपदार्थानां सर्जनम् अहं करोमि, त्वदीयस्वाप्निकानां पदार्थानां सर्जनं त्वं करोषि, अन्यः सः तदीयानां स्वाप्ने दृश्यमानानां पदार्थानां सर्जनं सः करोति। किञ्च अतः जीवस्यापि सत्यसङ्कल्पत्वं प्रजापतिवाक्ये उक्तमपि, अतः उक्तत्वात् सत्यसङ्कल्पत्वस्यापि विद्यमानत्वात् स एव स्रष्टा। यदा चेषः मुक्तो भवति, विजरो विमृत्युर्विशोको अधिगत्सः सत्यकामः सत्यसङ्कल्पः इत्येवं रूपेण परमपुरुषः एषः जोग्जीवति, गुणाष्टकविशिष्टः भवति। सत्यसङ्कल्पत्वं वर्तते जीवे। अतः किमर्थम् एषः स्रष्टा न भवेत्? अतः स्वाप्निकपदार्थानां सृष्टिकारणत्वं स्पष्टरूपेण अस्माभिः जीवविशेषः एव इति वाच्यः इति प्रबले पूर्वपक्षे प्राप्ते उच्यते। राद्धां तस्तु संध्ये सृष्टिः परमपुरुषस्यैव आहहिः इति प्रसिद्धो। परमपुरुषस्यैव सृष्टिः संध्ये स्वप्ने इति आहहि। सूत्रार्थं पश्य। संध्ये स्वप्ने श्रूयमाणा अर्थात् सृष्टिः स्वप्न दशाब्जीवेन कृताः। कुतः आहहि? सहि कर्ता। स्वप्नद्रष्टा तु एषः जीवः। अतः तत्कृते एव अभवत्। अतः सहि कर्ता इति वदति। यस्य दर्शनं स एव खलु कर्ता भवेत्। अन्यः तु आगत्य स्वप्नपदार्थानां सर्जनं कर्तुं न शक्नोति। अतः अहमेव जीवः कर्ता। तदेव श्रुतिर्वक्ति सहि कर्ता इति वक्ति। यद्यपि अग्रे भवता परमपुरुष एव सः इत्यनेन स्वीक्रियमाणः इति उच्यते, परन्तु तथापि कर्तृत्वं जीवे एव खलु वक्तव्यं। जीवस्य सत्यसङ्कल्पत्वं स्वाभाविकमपि संसारदशायां परमपुरुषसङ्कल्पात् तिरोहितम् इति न जीवस्य सत्यसङ्कल्पमात्रेण सृष्टृत्वम् उपपद्यते। अतः परमपुरुष एव सकलेतरपुरुषानुभवविषयान् तत्तत्पुरुषमात्रान्। सत्यं जीवः इति भाति, परन्तु सिद्धान्ते सत्यसङ्कल्पत्वं जीवस्य स्वाभाविकमिति अस्ति, परन्तु तत् स्वाभाविकं सत्यसङ्कल्पत्वं एतस्य संसारदशायां तिरोहितं भवति, आच्छन्नं भवति। अतः एतदीयं सत्यसङ्कल्पत्वमत्र कार्यं न करोति। अहं मदीयस्य कार्यस्य सङ्कल्पं करोमि, परन्तु अहं कर्तुं न प्रभवामि। यावता परमपुरुषस्य अनुग्रहविशेषः न भवति। अन्येषाञ्च बहूनां सहयोगादिकं न भवति।
तत्सर्वं वर्तते चेत् प्रयतमानः भवामि चेत् परमपुरुषस्य सहयोगः अस्ति चेत् अहं स्रष्टुं भवामि। अतः मदीयं स्रष्टृत्वमपि मदधीनं नास्ति, प्रत्युत तदधीनम्। अतः परमपुरुष एव कान् तत्तत्पुरुषानुभाव्यान् सर्वान् विषयान् सृजते। अतः स्वाप्नार्थान् परमपुरुषः एव सृजति। अतः पूर्वोक्तं सन्ध्ये सृष्टिः तस्य जीवस्यैव श्रुतिः तदेव आह इति कृतः आक्षेपः साधीयो न भवति। एवमेव निर्मातारञ्चैके पुत्रादयश्च एके शाखिनः निर्मातारं येनं जीवम् अङ्गीकृत्य उपपादयन्ति। स्वाप्नानाम् अर्थानाम् एके शाखिनः जीवं निर्मातारम् अधीयते, जीवमेव निर्मातारं वदन्ति। कथं? तत्रापि प्रमाणं दर्शयन्ति। य एषु जीवेषु सुप्तेषु जागर्ति कामं कामं निर्मिमाणः कः पुरुषः? सुप्तेषु सर्वेषु एषः जागृतो भवति जीवः। जागृतो भूत्वा कामं कामं निर्मिमाणः भवति। स्वकीय कामानुगुणं काम्यमानतया कामः, स्वकीय कामनानुगुणम् इच्छानुगुणम् इत्यर्थः। यथा इच्छा तथा स्वाप्निकानां पदार्थानां सर्जनं करोति। अतएव मया यद्विषयकं चिन्तनम् अधिकरूपेण कृतं तद्विषयकमेव स्वप्नादिकं पश्यामि। स्वप्ने तद्विषयकसमाधानादिकमपि अवाप्नोमि, पूर्णसुखादिकमपि अवाप्नोति, पूर्णदुःखादिकमपि अवाप्नोमि, अनुभवामि। तदपि चित्रविचित्ररूपेण निर्माणं करोमि। निर्माणस्य कृते किमपि लोके विद्यमाननियमादयः अपि न भवन्ति। अतः तत्तादृशान् चित्रविचित्रान्नपि पदार्थान् अहं पश्यामि। पुत्रादीनपि पश्यामि, चित्रविचित्रादीन् पुत्रान् पश्यामि। तत्र सुप्तेषु जागर्ति निर्मिमाणः इति उक्त्वा पुत्रादयश्च इत्यस्ति खलु, चकारः एव अर्थे अवधारणार्थे। एके शाकिनः निर्मातारं येनं जीवमेव ब्रुवन्ति। अत्र सर्वान् कामान् अश्नुते। किं तत्? यद्यदपेक्षितं सर्वं शतायुषः पुत्रपौत्रान् वृणीष्व इत्याद्युक्तरीत्या असङ्ख्यवर्षपर्यन्तमपि आयुष्यं तदपि अवाप्नोति। पुत्रपौत्रादि राशिम् अवाप्नोति, समृद्धकुटुम्बम् अवाप्नोति। परिपूर्णस्य कुटुम्बस्य कृते यावदपेक्षितम् ऐश्वर्यादिकं तावदपि अवाप्नोति स्वप्ने। तत्सर्वमपि एष एव सृजति।
तदेव यमसदनकाले तत्र उक्तं शतायुषः पुत्रपौत्रान् वृणीष यद्यदिच्छति तत्सर्वं परमपुरुषस्य अनुग्रहो नास्ति इति न वदामः अस्ति परन्तु तदनुग्रहेण एषः स्वतः एव स्वकीयचिन्तनानुगुणं स्वप्ने स्वाप्निकान् पदार्थान् सृजति यथा अहम् अत्र एकं पुस्तकम् आरचनीयमिति सङ्कल्पं करोमि तदानीं मनसा एव पूर्णरूपेण पुस्तके कथं भवितव्यं किं भवितव्यं प्रथमपत्रे किं स्यात् द्वितीयपत्रे किं स्यात् विषयनिरूपणं कस्मात् आरब्धव्यं कत्र कत्र कुत्र कुत्र प्रकरणान्ते निरूपणम् अवसानं पूर्णं कर्तव्यं पुनरारब्धव्यं सर्वं मानसिकरूपेण पूर्णरूपेण सर्जनं करोमि यथा मदीयचिन्तने सृष्ट्यादिकं करोमि तथा अहं स्वप्नेपि स्वकीयज्ञानेन सर्वमपि सृजामि मत्कृते भोगार्थं यदपेक्षितं तत्सर्वं सृजामि अतः सन्ध्ये सृष्टिकर्ता एषः जीवः एव इति पुनरपि प्रबले आक्षेपे प्राप्ते वक्ति मायामात्रं तु कार्त्स्न्येनाभिव्यक्तस्वरूपत्वात् तु शब्दो पक्षं व्यावर्तयति पक्षो विपरिवर्तते न जीवेन सृष्टं स्वप्नार्थजातम् अपि तु पारमेश्वरमायामात्रं मायामात्रं परमपुरुषस्य मायामात्रमिदं कस्य परमेश्वरसम्बन्धि माया एष पारमेश्वरं मायिकम् इदं निखिलं सः मायाम् अवलम्ब्य एव प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया इत्युक्तरीत्या मायारूपमेव इदं निखिलमपि प्राकृतिकमेव इदं निखिलमपि प्रकृतिसम्बद्धमेव इदं निखिलमपि केवलम् आवेशमात्ररूपेण विद्यमानम् परमेश्वरस्य माया अतः पारमेश्वरमायामात्रम् इति वदति स्वाप्नम् अर्थजातं जीवेन सृष्टं न सः ईश्वरः अपि कथं सृजति तदपि निरूपयति मां विहाय अन्यस्य कस्यापि अनुभवगोचरः न भवेत् केवलं मत्कृते एव अनुभवगोचरः भवेत् सकल इतर पुरुष अनुभव अविषयम् केवलं तदेक अनुभाव्यं यः स्वप्नं पश्यति तत्कृते एव अनुभवः भवति तदपि स्वप्नकाले एव अनुभवः स्वप्नात् बहिरागच्छति चेत् पुनरनुभवो नास्ति स्वप्नात् बहिः सुषुप्तो गच्छति चेदपि नास्ति स्वप्नात् पूर्वतन अवस्थां जाग्रदवस्थां प्राप्नोति चेदपि नास्ति अतः स्वप्नकाल एव अवसानं भवेत् तथा स्वर्ण अश्वः सृष्टः सोऽपि स्वर्ण अश्वः स्वप्नकाले एव भवति स्वप्नात् पूर्वकालेपि न भवति स्वप्नात् अनन्तरकालेपि न भवति तदानीं तु सम्यक् अनुभवति स्पर्शपुरस्सरं स्वर्ण अश्वम् आरुह्य गच्छति तत्तादृशपर्यन्तमपि सुखादिकम् अनुभवति अतः तत्कालावसानान् तदपि आश्चर्यरूपान् किलो परिमितमपि स्वर्णं न आलोकितं तत्तादृशस्य मत्कृते
सहस्र किलो परिमितम् अश्वादिकं स्वर्ण अश्वादिकं वज्र खचितादि अश्वादिकं दृष्टं भवति, स्वप्ने दर्शनं भवति। अतः आश्चर्यरूपानपि सृजति। मनसापि चिन्तयितुं न शक्यते, तत्तादृशमपि स्वप्ने दर्शनादिकं भवति। अतः आश्चर्यरूपम् अर्थजातम् ईश्वरः सृजति। कुतः? ईश्वरस्य कृते अस्ति सत्यसङ्कल्पत्वं, परन्तु तत् सत्यसङ्कल्पत्वं संसारदशायाम् अभिव्यक्तं न भवति। कुतः? मायया आच्छन्नं संकुचितः एषः जीवः संसारदशायां। जीवस्य स्वतः सत्यसङ्कल्पत्वादेः कृत्स्नस्य संसारदशायाम् अनभिव्यक्तस्वरूपत्वात् विजरो विमृत्युर्विशोको जिगत्सः सत्यकामः सत्यसङ्कल्पत्वः सत्यसङ्कल्पः इत्यादयः ये गुण अष्टौ गुणाः वर्तन्ते, ते सर्वेपि जीवस्य वर्तन्ते, परन्तु संसारदशायाम् अभिव्यक्ताः न भवन्ति। स्वकीय प्रारब्ध कर्मानुगुणत्वेन रूपेण एतत् सर्वमपि आच्छन्नं भवति। अतः तस्य संकल्पमात्रेण सृष्टत्वं नोपपद्यते। संकल्पमात्रेण सृष्टत्वं तु तस्य न सम्भवति। तादृशसामर्थ्यस्य इदानीम् अभावात्, संकुचितत्वात्। अतः कामं कामं पुरुषो निर्मिमाणः इति चेत् परमपुरुषमे कामं कामं पुरुषो निर्मिमाणः इत्यस्ति खलु। चेत् कामं कामं पुरुषः इति चेत् परमपुरुषः इत्यर्थः। परमपुरुषः एव स्वकीय संकल्पानुगुणम् एतस्य प्रारब्धकर्मानुगुणत्वेन रूपेण यद्यदपेक्षितं तत्सर्वं सृजति। लोके कदाचित् तत्तादृशम् अनुभोक्तुमपि न शक्यते। तत्तादृश अनुभवादिकम् एतस्य कृते अन्तरिक्षलोके एव एकं नगरं सृष्टं भवति, तत्र एषः राजा भवति। तत्सर्वं पश्यति, तत्तादृशमपि सर्जनं सः परमपुरुषः एव। अतः परमपुरुषः कामं पावं पुरुषो निर्मिमाणः इति चेत् परमपुरुषः निर्मिमाणः इत्यर्थः। परमपुरुषमेव निर्मातारमय आह य एषु सुप्तेषु जागर्ति। सर्वे सुप्ताः भवन्ति, तदानीम् एषः जागृतो भवति। कः? परमात्मा जागृतो भूत्वा मत्कृते यादृशम् अनुभवादिकम् अपेक्षितं तत्तादृशं स्वाप्निकं पदार्थजातं सृष्ट्वा मत्कृते यथा अनुभवो भवेत् तथा करोति। यावदनुभवो भवेत् तावदेव करोति। अथा वक्ति सम्पूर्णः लोकः तस्मिन् परमपुरुषे पूर्णरूपेण श्रितः आश्रितः। तं परमपुरुषं न कोऽपि अत्येतुं शक्नोति। तदु नात्येति कश्चन। उ इति अवधारणे तं न एव कोऽपि अत्येति, न अत्येत्येव। अतिक्रमणं कर्तुमेव न शक्नोति, न करोत्येव कोऽपि। अतः तदतिक्रमणं कदापि न भवति। अतः स एव स्रष्टा। तदीयनियमनानुगुणत्वेन रूपेण इव अहं मत्कर्मानुगुणम् अनुभवामि। सः अनुभावयति, अतः अनुभवामि। तदेव उपक्रमे उपसंहारे विद्यमानं वाक्यम् आलोकनीयम्।
मध्ये यदायाति तद्वाक्यादिकं कदाचित् सही कर्ता इत्यादि रूपेण अस्ति चेदपि सः इत्यनेन जीवात्मानमपि स्वीकर्तुं शक्यते खलु, जीवात्मनि अपि सत्यसङ्कल्पत्वादिकं वर्तते खलु इत्यादिना आक्षेपादिकं कर्तुं शक्यते। परन्तु तत् उपक्रम उपसंहार आधारेण मध्ये उच्यमानः कः इति निर्धार्यः। उपक्रमेऽपि परमपुरुषः, उपसंहारेऽपि परमपुरुषः, तर्हि मध्ये जीवः इति कथं स्यात्? स एव खलु भवेत्। अतः स्पष्टयति उपक्रम उपसंहारयोः परमपुरुष असाधारणधर्मप्रतीतेः परमपुरुषस्यैव उपपादनं भवति इत्याकारकेण वक्तुं योग्यत्वेन रूपेण तदीयाः धर्माः परमपुरुषधर्माः कीर्तिताः भवन्ति। यतः मध्येऽपि उच्यमानः अयं सही कर्ता इत्यादिना परमपुरुषः एव न जीवः। सही कर्ता इति च तेन ऐकार्थ्यात् सही कर्ता इत्येतद्वाक्यमपि परमपुरुषे अन्वितं भवत्येव। अतः परमपुरुषेण सह सही कर्ता इत्यस्य वाक्यस्यापि अन्वयो भवति, एकार्थता सम्भवति। यः अर्थः तत्र परमपुरुषः इति प्रोक्तः स एव अत्र सही कर्ता इत्यनेनापि परमपुरुषः इति उच्यमानो भवति। सही कर्ता परमपुरुषः कर्ता न तु जीवः। स्वाभाविकं चेत् जीवस्य सत्यसङ्कल्पत्वादिकं कथं नाभिव्यज्य अस्तु, स्वाभाविकरूपेण विद्यमानः एते गुणाः विजरो विमृत्युर्विशोको विजिगत्सो अपिपासः इत्यादयः, तर्हि तेषाम् अभिव्यञ्जनम् एतत् संसारदशायां किमर्थं न भवति इति कदाचित् शङ्का भवेत्। तदर्थं वक्ति पराभिध्यानात् तु तिरोहितं। परस्य परमपुरुषस्य अभिध्यानात् अनुसन्धानात् एतत् तिरोहितं भवति। परमपुरुष अभिध्यानात् तस्य स्वाभाविकं स्वरूपं परमपुरुषस्य आदेशादेव एतत् तिरोहितं भवति। कुतः? स्वेन कृतस्य अपराधस्य वशात्। मया यद् अपराधादिकं कृतं तदाधारेण मत्कृते परमपुरुषस्य स्वरूपं स्वकीयं सत्यसङ्कल्पत्वादि स्वरूपादिकं निखिलमपि आच्छन्नं भवति। यदा अहं मन्दं परमपुरुषस्य अनुसन्धाने, तस्य ध्याने, तस्य दास्यतायां, तदीये कैङ्कर्ये, तस्मिन्नेव सतत अनुसन्धाने लीनो भवामि, तदानीं मन्दं स्वकीयं स्वरूपादिकं स्वस्मै प्रकाशमानं भवति। यावत् प्रकाशते तावदहं समर्थो भवामि, तावद् विजरो भवामि, तावद् विमृत्युः भवामि, नाम तादृशस्य अनुभवः भवति इत्यर्थः। अतः महापुरुषाः, योगिनः, सन्यासिनः, परिव्राजकाः, वैराग्यशीलाः, भक्तिरूपापन्नज्ञानेन परमपुरुषस्य सर्वदा अनुसन्धानं कुर्वाणाः ते सर्वेपि परमपुरुषात् अनन्तरं विद्यमानाः सत्यसङ्कल्पाः भवन्ति। शोको न भवति तेषां कृते अधिकं। विशोकाः, जुगुप्सापि न भवति, बुभुक्षादिकमपि न भवति, दाहादिकमपि अधिकं न भवति। लोकेषणायाः अभावात्, वित्तेषणायाः अभावात्, धनेषणायाः अभावात्, भोगेषणायाः अभावात् दाहादिकमपि न भवति। अतः सः परमपुरुषस्य अभिध्यानं यावत् भवति तावत् प्रकाशमानं भवति, मन्दं। परमपुरुषस्य अभिध्यानं नास्ति, परमपुरुषस्य निग्रहः वर्तते, तत्र कारणं मदीयः अपराधः, तदानीं परमपुरुषस्य अनुशासनात् एतत् सर्वमपि तिरोहितं भवति। अतः कृतापराधतया तिरोहितं
अत एव एतस्य कृते बन्धो भवति संसारे। यदा च अपराधः तस्य शिक्षादिकम् अनुभूतं, संसारदशायां दुःखादिकम् अनुभूतं, कृतं सर्वमपि पुण्यं पापं सर्वम् अनुभूतं, तदानीं तु तस्य अत्ययः भवति, नाशो भवति। अनन्तरं परमपुरुषम् अधिगच्छति, नाम गुणाष्टकविशिष्टः भवति, सत्यसङ्कल्पः भवति, स्वाभाविकः सः गुणः तदानीम् आविष्कृतः भवति। अस्य जीवस्य बन्धविपर्ययौ अपि, बन्धः बन्धाभावः मोक्षः, तदुभयमपि तस्मादेव परमपुरुषस्य कृपाविशेषादेव इति श्रूयते। अस्मिन् लोकेपि अस्माकं श्वासोच्छ्वासादिरूपं यत् प्राणनं वर्तते तदपि तस्य परमपुरुषस्य आसमन्तात् काशते इति आकाशशब्दवाच्यस्य प्रकाशभूयिष्ठस्य परमपुरुषस्य अनुग्रहात्। तं विना परमपुरुषम् आकाशशब्दवाच्यं प्रकाशमानं परमपुरुषं विना अन्यः कः अस्माकं प्राणनं कारयेत्, उच्छ्वास निश्वासादिकं कारयेत्? को हि अन्यः प्राण्यात्? परमपुरुषं तं भगवन्तं विना अन्यः कः प्राण्यात्? चिन्तयामः वयम्, अहमेव स्वतः प्राणनं कुर्वन्नस्मि, मत्प्राणनादिकं मदीयाः पुत्रबान्धवादयः, राजानः, राजकीयपुरुषाः, एवञ्च उद्योगप्रदाता, एते सर्वेपि अस्माकम् उच्छ्वासनिश्वासादिकं कारयन्तो वर्तन्ते इति वयं चिन्तयामः। परन्तु एते केऽपि अस्माकं प्राणनादिकम् उच्छ्वासनिश्वासादिकं जीवनादिकं न कारयन्तो वर्तन्ते, अनुग्रहं कुर्वन्तो वर्तन्ते, अपि तु स एव तं परमपुरुषम् आकाशं विहाय, आकाशशब्दवाच्यं विहाय कः अन्यः प्राण्यात्? अतः एष एव परमपुरुष एव आकाशशब्दवाच्य एव अस्मान् उच्छ्वासनिश्वासादिकं प्राणनादिकं जीवनादिकं निखिलम् ऐश्वर्यादिकं योजयन् आनन्दयाति, आनन्दं कारयति। आनन्दयाति इति श्रौतप्रयोगः। परञ्ज्योतिरुपसम्पद्य स्वेन रूपेणाभिनिष्पद्यते, तत्तादृशं परमपुरुषं यदा साक्षात्कृतवान् तदानीं बन्धात् विपर्ययो भवति, नाम मुक्तिः भवति, नाशो संसारनाशः भवति। तदानीम् एषः गुणाष्टकविशिष्टः भवति, तिरोहितं प्रकाशते। सत्यसङ्कल्पत्वादिकं स्वाभाविकं गुणादिकं यदासीत् तत् प्रकाशमानं भवति एतस्य कृते इत्यर्थः। तावत्पर्यन्तं तु संसारदशायां तिरोहितमेव, कृत अपराधात् एतत् सर्वमपि तिरोहितं भवति। इत्यादौ तिरोधानप्रकारमाः। देहयोगाद्वासोऽपि, तिरोधानभावः अपि देहयोगात्, देहस्य अस्य योगः सम्बन्धः अभवत्, अतः स्वाभाविकम् एतदीयं स्वरूपादिकं तिरोहितं भवति। देहयोगः कर्मानुगुणः भवति, योन्यादिना प्रविश्य उपजनिः, अतः तद्वारा अभवत्। देहयोगाद्वा सोऽपि, देहयोगात् सः तिरोधानभावः भवति इत्यर्थः। इति विकल्परूपेण अपरमपि एतस्य कृते समाधानं। कथं सत्यसङ्कल्पत्वादिकं तिरोहितं भवति चेत् देहयोगात् भवति। परमपुरुषस्य निग्रहस्य विद्यमानत्वात् तिरोहितं भवति। परमपुरुषस्य निग्रहस्य विद्यमानत्वादेव हेतोः कृतापराधानुगुणत्वेन रूपेण अस्मत्कृते
शरीरसम्बन्धादिकं भवति अतः शरीरसम्बन्धो जातः अतः स्वाभाविकः गुणविशेषः तिरोहितः सत्यसङ्कल्पत्वादयः देवमनुष्यादि देहाकारपरिणत अचिद्योगात् देहाकाररूपेण विद्यमान अचित् सम्बन्धस्य योगात् सृष्टिवेलायां नामरूपविभाग अनर्ह सूक्ष्मदशापन्ना अचिद्योगेन प्रलयकाले पुनः प्रलयकाले नामरूपविभाग अनर्ह अचिद्योगेन सूक्ष्मदशां प्राप्तो भवति। तदानीमपि एतस्य निग्रहः एव वर्तते। अतः देहयोगः अस्ति, अतः अनुभवो न भवति। सूक्ष्मदशा वा भवेत् स्थूलदशा वा भवेत्। यदा च देहयोगः इत्याकारकः अपगच्छति नाम मुक्तः भवति, परमपुरुषस्य अनुसन्धानं कृत्वा तदीय साक्षात्कारं प्राप्नोति, तदानीं तदीयाः स्वाभाविकाः एते सत्यसङ्कल्पत्वादयः गुणाः प्रकाशिताः भवन्ति। अतः सत्यसङ्कल्पत्वादीनां तिरोधानं भवति एतस्मिन् काले। वा इति विकल्पार्थे अतः सङ्कल्पमेव एषः तादृशरूपेण कर्तुं न शक्नोति। अतः स्वसङ्कल्पानुगुणं सर्जनमपि स्वप्नादौ एतत् संसारदशायां कर्तुं न शक्नोति। वाशब्दः विकल्पे इति एतत् तिरोधानं केन कारणेन इति चेत् परमपुरुषस्य निग्रहेण इति एकं पूर्वम् उक्तं सूत्रे। इदानीं तु परमपुरुषस्य निग्रहेण इत्येतदस्त्येव, तद्वा अथवा एतस्य कृते प्रकृतिसम्बन्धः आगतः देहयोगः, अतः तत् तिरोहितं भवति सत्यसङ्कल्पत्वादिकं। नाम सत्यसङ्कल्पत्वादीनां तिरोधानस्य कृते कारणद्वयं दर्शयति इत्यर्थः। सूचकश्च हि श्रुतिः आचक्षते च तद्विदः। तद्विदः नाम स्वप्नविदः स्वप्नस्य सूचकमिति खलु वदन्ति। श्रुतिरपि आचक्षते तदेव। स्वप्नाः रथादयः न जीवसङ्कल्पकृताः अपि तु सूचकाः। सूचकं कः करोति? सूचनां सः करोति। मत्कृते स्वप्नादिकं सूचकम् इति तद्विदः वदन्ति, नाम स्वप्नविदः वदन्ति। स्वप्नविदः सूचकमिति वदन्ति चेत् सूचकस्य सर्जनम् अहं करोमि वा? मत्कृते सूचनम् अहमेव यच्छामि वा? मत्कृते सूचनाम् अन्ये एव खलु यच्छेत्। यथा जागृतावस्थायां मत्कृते सूचनादिकं भवन्तः यच्छन्ति। अतः कोऽपि पर्यावरणे विद्यमान कश्चन अभिव्यक्तिविशेषेण अहं तत् सूचनारूपेण स्वीकरोमि। अतः सूचनां तु अन्य एव यच्छति खलु। अतः यतः स्वप्नः शुभाशुभयोः सूचकः इति श्रुतिः श्रुतेरवगम्यते, श्रुत्या एव ज्ञायते शुभाशुभस्य सूचकं तत्। यज्ञाद्यनुष्ठानं करोति पूर्णरूपेण प्राणविद्यायाः अनुष्ठानं तत्पूर्णरूपेण अकरोत्, कृत्वा तदनुष्ठाय तत्रैव यज्ञशालायां निद्रां करोति, स्वपिति अनुसन्धानं कुर्वन् निद्रायां वशङ्गतो भवति। निद्रावशङ्गतो अभवत् तर्हि कृत प्राणविद्यायाः अनुष्ठानं सफलम् उत असफलम् इति कथं जानीयात् चेत् स्वप्ने कीदृशं दर्शनम् अभूत् तदाधारेण मदीय अनुष्ठानं सफलम् अथवा निष्फलम् इत्येवं रूपेण सः अवगन्तुं शक्नोति। तदानीं वक्ति यदा स्वप्ने स्त्रियं पश्यति तदानीं तत्र समृद्धिं जानीयात्। नाम मदीयं कर्म समृद्धमभूत्, कृतं कर्म समृद्धमभूत्,
सम्यक् वृद्धिम् अवाप्नोत्, सम्यक् फलेग्रही अभवत् इति अवगच्छेत्, तथा सूचनाम् उपपादनं श्रुतिरेव करोति। तस्मिन् स्वप्ननिदर्शने इति द्विवारम् अध्यायसमाप्तिद्योतकत्वेनापि विचिन्त्य उपपादयति। स्वप्ननिदर्शनानुगुणत्वेन रूपेण पूर्वं कृतस्य तस्य कर्मणः शुभाशुभसूचनादिकम् अवगन्तुं शक्यते इति श्रुतिर्वक्ति। श्रुतेः एव एतत् शुभाशुभस्य सूचनं स्वप्नम् इति ज्ञायते, अवगम्यते। अतः स्वप्ने पुरुषं कृष्णदन्तं वा अन्यत्र स्वप्ने यदि कृष्णदन्तं, कृष्णं कालावर्णविशिष्टं, कृष्णवर्णविशिष्टं, कृष्णदन्तं, कृष्णवर्णः दन्तोऽपि कृष्णवर्णः, एवं रूपेण पश्यति चेत् तदानीं स च स्वप्नस्य सूचनाविशेषः अशुभः इत्यादिषु स्वप्नाध्यायविदः आचक्षते। तद्विदः स्वप्नाध्यायविदः आचक्षते। जीवसङ्कल्पकृतत्वे हि सूचकत्वं न सम्भवति। जीवसङ्कल्पेनैव एतत् सर्वं सृष्टमिति चेत् तस्य कृते सूचनम् इत्येवं रूपेण कथं भवेत्? अतः जीवसङ्कल्पकृतं नास्ति, परमपुरुषसङ्कल्पकृतं तत् स्वप्नसृष्ट्यादिकं, स्वाप्निकपदार्थादिकं। सत्यसङ्कल्पकृतत्वे हि शुभानां यदि सत्यसङ्कल्पत्वेन कृतं तर्हि अहं सूचनां स्वप्ने शुभमेव यच्छामि। किमर्थम् अहम् अशुभं सङ्कल्पं करोमि? अतः शुभानामेव सूचकान् अर्थान् सृष्ट्वा तानेव पश्यति यदि स्वयमेव सत्यसङ्कल्पः तर्हि। अतः स्वप्नानाम् अर्थानां स्रष्टा स्वयं न, परः अन्यः तत्समर्थः, समस्तप्रपञ्च सृष्टिसमर्थः परमपुरुषः एव स्वाप्निकपदार्थानामपि स्रष्टा। तस्मादन्यः कोऽपि न भवितुमर्हति इति सन्ध्ये सृष्टिराहि निर्मातारञ्चैके पुत्रादयश्च मायामात्रन्तु कार्त्स्न्येनानभिव्यक्तस्वरूपत्वात् पराभिध्यानात् तिरोहितं ततो ह्यस्य बन्धविपर्ययौ देहयोगाद्वासोऽपि सूचकश्च हि श्रुतेराचक्षते च तद्विदः इति षट्सूत्रात्मकम् इदं सन्ध्याधिकरणं सम्पूर्णम्। श्रीमते रामानुजाय नमः। तदग्रे तदभावाधिकरणम् अग्रिमे वर्गे आलोकयामः। जय श्रीमन्नारायण।